वर्यादेशते प्रश्नकृतो लोकहितो नृप आत्मवित्सम्मतः पुंसा श्रोतव्यादिषु यः परः श्रोतव्यादिनिराजेन्द्र नृणां सन्ति सहस्रशः अपश्यतामात्मवत्तत्त्वं गृहेषु गृहमेधिनां निद्रया ह्रियते नक्तं व्यवाहेन च भावयः दिवाचार्थे हया राजन् कुटुम्बभरणेन वा देहापत्यकलत्रादि स्वात्मसैन्येष्वसत्स्वपि तेषां प्रमत्तो निधनं प्रसन्नपि न पश्यति तस्मात् भारत सर्वात्मा भगवान् ईश्वरो हरिः श्रोतव्य कीर्तितव्यश्च स्मर्तव्यश्चेच्छता भवयम् एवान् साख्ययोगाभ्यां स्वधर्म परिनिष्ठया जन्मलाभ परपुंसाम् अन्ते नारायण स्मृतिः प्रायेण मुनयो राजन् निवृत्ता विधिषेधः निगृह्यस्था स्रवन्ते स्म गुणानुकथने हरेः इदं भागवतं नाम पुराणं ब्रह्मसंहितम् अधीतवान् द्वापरदो पितृद्वैपायनादहम् परिनिष्ठितोऽपि नैगुण्ये उत्तमश्लोकलीलया गृहीतचेता राजर्षे आख्यानं यदधीतवान् तदहं तेऽभिसास्यामि महापौरुषिको भवान् तस्या श्रद्धयामाशु स्यान्मुकुन्दे मति सतिः एतन्निविद्यमानानाम् इच्छता कुतो भयं योगिनां नुपनिर्भिन्नं हरे नामानुकीर्तनं किं प्रमत्तस्य बहुभिः परोक्षे हायनेरिह वरं मुहूर्तं विदितं घटेत श्रेयसे यतः खट्वाङ्गुनाम राजर्षि ज्ञात्येतामिहायुषः मुहूर्तात् सर्वमृत्सृज्यं गतवान् भयं हरि तवाप्येतर्हि गौरव्यं सप्ताहं जीवितावधिः उपकल्प्य तत्सर्वं तावद्यस्मात् पराहिकम् अन्तकाले तु पूरुष आगते गतसाध्वसः छिन्द्यादसङ्क्षणक्षस्त्रेण स्पृहां देहे नुयेच्चतं गृहात् प्रवज्जितो धीरपुण्यतीर्थजलाप्लुतः शुचो विविक्त आसीनो विधिवत्कल्पितासने अभ्यसेन्मनसा शुद्धं त्रिवृद्ब्रह्माक्षरं परम् मनो यच्छेजितं श्वासो ब्रह्मबीजम् अविस्मरन् नियच्छे विषयेभ्योक्षान् मनसा बुद्धिसारथि मनः कर्मभिराक्षिप्तं शुभार्थे धारये धिया तत्रैका वयं ध्यायेत् व्युच्छिन्नेन चेतसा मनो निर्विषयं युक्त्वा ततः किञ्चन न स्मरेत् पदं तत्परमं विष्णो मनो यत्र प्रसीदति रजस्तमोभ्यामाक्षिप्तं विमूढं मनात्मनः यक्षेद्धारणया धीरो हन्ति या तत्कृतं मलं यस्या सन्धार्यमाणायां योगिनो भक्तिलक्षण आशु सम्पद्यते योग आश्रयं भद्रमीक्षत यथा सन्धार्यते ब्रह्मन् धारणा यत्र सम्मता यादृशी वा हरेदाशु पुरुषस्य मनोमलं जितासनो जितश्वासो जितसङ्गो जितेन्द्रियः स्थूले भगवतो रूपे मनः सन्धारये धिया विशेषस्तस्य देहोऽयं स्थविष्ठश्च स्थवीयसां यत्रेदं दृश्यते विश्वं भूतं भव्यं भवच्च सत् आण्डकोशे शरीरेऽस्मिन् सप्तावरणसंयुते वैराज पुरुषो ह्योऽसो भगवान् धारणाश्रयः पातालमेतस्य हि पादमूलं पठन्ति पाष्णी प्रपदे रसातलं महातलं विश्वसृजोऽथ गुल्फो तलातलं वे पुरुषस्य जङ्गे द्वे जानुनी सुतलं विश्वमूर्ते रुरुद्वयं वितलं चातलं च महीतलं तज्जगनं महीपते नभस्थलं नाभिसतो गृह्णन्ति उरस्थलं ज्योतिरनीकमस्यं ग्रीवामहर्वदनं वेजनोऽस्य तपोरराटी विदुरादिपुंस सत्यं तु शीर्षाणि सहस्रशीर्ष्ण इन्द्रादयो बाहव आहुरुस्त्रा कर्णो दिश श्रोत्रमुष्मशब्द नासत्यदस्त्रो परमस्य नासे घ्राणोऽस्य गन्धो मुखमग्निरुद्ध द्यौ रक्षिणी चतुर्भुत्प्रतङ्ग पक्ष्माणि विष्णोरहनि उभे च तद्भ्रूनिजृम्भ परमेष्ठिधिष्णय मापोस्तालुरसैव जिह्वा छन्दास्य दन्तस्य शिरो गृह्णन्ति दंष्ट्रायमस्नेहकला द्विजानि हासो जनोन्मादकरी च माया दुरन्तसर्गो यदपाङ्गमोक्ष व्रीडोत्तरोष्टोधर एव लोभो धर्मस्तनो धर्मपथोऽस्य पृष्ठम् कस्तस्य बेड्रं वृषणो च मित्रो कुक्षी समुद्रागरयोऽस्ति संगा नद्योऽस्ति नाड्योऽथ तनूरुहाणि महीरुहा विश्वतनो नृपेन्द्र अनन्तवीर्यश्वसितं मातरिश्वा गतिर्वयं कर्मगृणप्रवाह ईशस्य केशान् विदूरम्बुवाहान् वासन्तु सन्ध्यां कुरु वर्यभुम्न अव्यक्तमाहुहृदयं मनश्च स चन्द्रमा सर्वविकारकोश
विज्ञानशक्ति महिमाननन्ति सर्वात्मनोऽन्तःकरणं गिरित्रम् अश्वाश्वर्यू उष्ट्रगजानखानि सर्वे मृगा पशवः श्रोणिदेशे वयांसि तद्व्याकरणं विचित्रं मनोमनीषा मनुजो निवास गन्धर्वविद्याधरचारणाप्सर स्वरस्मृति सासुरानि कवीर्यं ब्रह्माननं क्षतभुजो महात्मना विडूरङ्घ्रिश्रित कृष्णवर्ण नानाविधाजित्य गणोपपन्नो द्रव्यात्मकः कर्मवितानयोगः यानसा विश्वरविग्रहस्य यः सन्निवेशकथितो मया ते सन्धार्यतेऽस्मिन् वपुषि स्थविष्टे मनस्वबुद्ध्या न यतोऽस्मि किञ्चित् स सर्वधीवृत्त्यनुभूत सर्व आत्मा यथा स्वप्नजनेक्षिते के तं सत्यमानन्दनिधिं भजेत नान्यत्र सज्जेद यतः आत्मपात इति श्रीमद्भागवते महापुराणे पारमहंस्या संहिताया द्वितीयस्कन्धे महापुरुषसंस्थानवर्णने प्रथमोऽध्यायः। एवं पुरा धारणयात्मयोनि नष्टा स्मृति प्रत्यवृद्ध्यदृष्टात् तथा ससन्देदमोघदृष्टि यथाप्ययागप्राग्व्यवसाय बुद्धि शाब्दस्य हि ब्रह्मण एष पन्था यन्नाम विध्यायति धीरपार्थे परिभ्रमस्तत्र न विन्दते अर्थान् मायामये वासनयाशयान् अतः कवीनामसु यावदर्थ स्वादप्रमत्तो व्यवसाय बुद्धि सिद्धेऽन्यार्थार्थेन यत्तेत तत्र परिश्रमं तत्र समीक्षमाण सत्यांक्षितो किं कपिशो प्रयासे ब्राहो स्वसिद्धे उपब्रह्मणे किं सत्यञ्जलो किं पुरुधान्नपात्र्या दिग्वल्करादोस्सति किं दुकूले चीराणि किं पथि न सन्ति दिशन्ति भिक्षां नैवाङ्घ्रिपापरभृतः सरितोऽप्यशुष्यन् रुद्धा गुहा किविजितोऽपि नोपसन्नान् कस्माद् भजन्ति कवयो धनमुन्निबन्धान् एवं स्वचित्ते स्वत एव सिद्ध आत्मा प्रियोऽर्थो भगवान् अनन्त तं निवृतो नियतार्थो भजेत संसारहेतु परमश्च यत्र कस्तान्तु नाद्यन्तपरानुचिन्ता मृते पशून् सति नाम युज्यात् पश्यञ्जनं पतितं वैतरण्यां स्वकर्मजान् परिपाञ्जुषाणां केचित् स्वदेहान्तरदयावकाशे प्रादेशमात्रं पुरुषं वसन्तं चतुर्भुजं कञ्जरथाङ्गशङ्ख गदाधरं धारणया स्मरन्ति प्रसन्नवक्त्रं नलिनायते क्षणं कदम्बकिञ्जल्कपिशङ्गवाससं लसद्महारत्नहिरण्मयाङ्गदं स्फुरद्महारत्नकिरीटकुण्डलम् उन्निद्यरत्पङ्कजकर्णिकालये योगेश्वरास्थापितपादपल्लवं श्रीलक्ष्मणं कौस्तुभरत्नकरन्दरं मम्लानलक्ष्म्यावनमालयाचितं विभूषितं मेखलयाङ्गिलीयके महाधनेनुपुरकङ्कणादिभिः स्निग्धामकुञ्चितनिलत्कुन्तले विरोचमानान् हसानपेशलम् अदीनलीलाहसिते क्षणोल्लसद् भ्रूभङ्गसङ्कोचितभुर्यनुग्रहम् इक्षेद चिन्तामयनेन ईश्वरं यावन्मयो धारणयावतिष्ठते एकैकशोऽङ्गानि धीयानुभावयेत् पादादियावद् गदाभृत जितं जितं स्थानमपोह्य धारयेत् परं परं शुध्यति धीर्यथा यथा यावन्न जायेत परावरेऽस्मिन् विश्वेश्वरे द्रष्टति भक्तियोग तावत् स्थवीय पुरुषस्य रूपं क्रियावसाने प्रयतः स्मरेत स्थिरं सुखं चासनमाश्रितो यति यदा जिहासुरिममङ्गलोकं काले च देशे च मनो च सज्जेत् प्राणान्यच्छेद मनसा जितासु मनस्वबुद्ध्यामलया निरम्य क्षेत्रज्ञ एतां निनमेन तमान्पनि आत्मनवरुद्ध्य धीरो लब्धोपशां विरवेत कृत्यात् न यत्र कालो निमिषा परप्रभु कुतो न देवाजगताय ईशिरे न यत्र सत्त्वं न रजस्तमश्च न वै विकारो न महान् प्रधानम् परं पदं वैष्णवमानन्ति तद् यन्नेति नेति उत्सृतसृक्षव विसृज्य दौरात्मनमन्यसौरदा रदोपगृह्यार्धपदं पदे पदे इत्थं मुनिस्तु परवेदव्यस्थितो विज्ञानदृग्वीर्यसुरन्धिताशय स्वपार्ष्णिनापीड्यगुदं ततो नीलं स्थानेषु षट् सुन्नमयेज्जिकल्क्लम नाभ्यासितं हृद्धिरोप्य तस्मा दुदानगत्यो रसितं नयन्मुनि ततोऽनुसन्धाय धिया मनस्वी स्वत्तादुमूलं शनकेर्नयेत तस्माद् भ्रुवो अन्तरमुन्नतेतं निरुद्ध सप्तानेनोनपेक्ष स्थित्वा मुहूर्तार्ध अकुण्ठदृष्टि निर्भिद्य मूर्धन् विसृजेत् परं गत यदि प्रयास्यन्नृपपारमेष्ठ्यं वैहायसानामुदयद्विहारम् अष्टाधिपत्यं गुणसन्निवायि सहैव गच्छेन्मनसेन्द्रियैश्च योगेश्वराणां गतिमाहुरन्त बहिः त्रिलोक्या पवनान्तरात्मान्
न कर्मभिस्ता गतिमाप्नुवन्ति विद्यातुपयोगो समाधिबाजां वैश्वानरं याति विहाय सागता सुषुम्ना ब्रह्मपथेदशोचिता विदूतकल्कोथ हरेरुदस्तात् प्रयाति चक्रं नुपशैषुमारम् तद्विश्वनाभिं त्वतीर्य विष्णु रणीयसा विरजेनात्मनेक नमस्कृत्यं ब्रह्मविदामुपेति कल्पायुषो यद्विबुधा रमन्ते अथो अनन्तस्य मुखानलेन दन्दह्यमानं स निरीक्ष्य विश्वं निर्याति सिद्धेश्वरजुष्टतिष्णं यत्ते पराद्यं तदुपारमेष्ट्यं न यत्र शोको न जरा न मृत्यु नोर्तिर्नदोद्वेगश्रुते कुतश्चित् कच्चित्तदोऽयं कृपया निदं विदा दुरन्तदुःखप्रभवानुदर्शनात् ततो विशेषं प्रतिपद्य निर्भय स्तेनात्मना नोनलमूर्तितत्त्वदन् ज्योतिर्मयो वायुमुपेत्य काले ग्राह्यव्यात्मनं खं बृहदाङ्गिलिङ्गं घ्राणेन गन्धं रसनेन वैरसं रूपं तु दृष्ट्या श्वसनं त्वचैव श्रोत्रेण चोपेत्य नभो गुणत्वं प्राणेन चाकूतिमुपेति योगी स भूतसूक्ष्मेन्द्रियसन्निकर्षं मनोमयं देवमयं विकार्यं संसाद्यगत्या सहतेन याति विज्ञानतत्त्वं गुणसन्निरोधं तेनात्मनात्मानमुपेति शान्तम् आनन्दमानन्दमयोऽवसाने एतां गति भागवती गतो य स वै पुनर्नेह विसज्जतेऽङ्ग एते श्रुति ते द्रुपवेदगीते त्वय्याभिपृष्टे सनातने च ये वै पुरा ब्रह्मण आह पृष्ट आराधितो भगवान् वासुदेव न यन्नोऽन्य शिवः पन्था विशतः संसृताविह वासुदेवे भगवती भक्तियोगो यतो भवेत् भगवान् ब्रह्मकास्येन तिरन्वीक्ष्य मनीषया तद्भवत्स्य कूटस्थो रतिरात्मन्यतो भवेत् भगवान् सर्वभूतेषु लक्षितस्वात्मना हरिः दृश्ये बुद्ध्यादिभिः दृष्टा लक्षणैरनुमापके तस्मात् सर्वात्मना राजन् हरिः सर्वत्र सर्वदा श्रोतव्य कीर्तितव्यश्च स्मर्तव्यो भगवान् नृणाम् पिबन्ति ये भगवद आत्मनः सतां कथामृतं श्रवणपूटेषु संवृतं पुनन्ति ते विषयविदूषिताशयं व्रजन्ति तच्चरणसरोरुहान्तिकम्। इति श्रीमद्भागवते महापुराणे पारमहंस्या संहिताया द्वितीयस्कन्धे पुरुषसंस्थानवर्णन नाम द्वितीयोऽध्यायः। एवम् एतन्निगदितं पृष्टवान् यद्भवान् मम नृणां यन्म्रियमाणानां मनुष्येषु मनीषिणां ब्रह्मवर्चसकामस्तु यजेन ब्रह्मणस्पतिम् इन्द्रियकामस्तु प्रजाकामप्रजापतिं देवीं मायातु श्रीकाम तेजस्कामो विभावसुं वसुकासो वसुनरुद्रान् वीर्यकामोऽथ वीर्यवान् अन्नाद्यत्काम तत् अदिति स्वर्गकामोदिते सुतान् विश्वान् देवान् राज्यकाम सान्द्यान् संसाधको विशाम् आयुष्कामो अश्विनो देवो पुष्टिकाम इलां यजेत् प्रतिष्ठाकाम पुरुषो रोदसी लोकमातरो रूपाभिकामो गन्धर्वान् स्त्रीकामोऽप्सर उर्वशीम् आधिपत्यकाम सर्वेषां यजेत परमेष्ठिनं यज्ञं यजेद् यशस्काम कोशकाम प्रचेतसं विद्याकामस्तु गिरीशं दाम्पत्यार्थ उमा सतिं धर्मार्थ उत्तमश्लोकं तन्तुं तं तं पितॄन् यजेत् रक्षाकाम पुण्यजनानो यस्कामो मरुदद्गणान् राज्यकामो मनुं देवान् निरुतिं त्वभिचरन् यजेत् कामकामो यजेत् सोमम् अकामः पुरुषं परम् अकामः सर्वकामो वा मोक्षकाम उदारधि तीव्रेण भक्तियोगेन यजेत् पुरुषं परम् एतावानेव यजतामिह निःश्रेयसोदयः भगवत्यचलो भावो यद भागवतसङ्गतः ज्ञानं यदा प्रतिनिवृतगुणाभिचक्र आत्मप्रसाद उत च यत्र गुणेष्वसङ्ग कैवल्यसम्मतपथस्त्वथ भक्तियोग को निवृतो हरिकथा सुरतिं न कुर्यात् इत्याभिव्याहतं राजा निशम्य भारतर्षभ किमन्यः भूयो वैयासकी ऋषिं कविम् एतत्याशुष्यान् विद्वन्सूत नोर्हसि भाषितुं कथा हरिकथोदर्का स्यास्यु सदति ध्रुवं स वै भागवतो राजा पाण्डवेयो महारथः बालक्रीडनके क्रीडन् कृष्णकीणां याददे वैवासयकी भगवान् वासुदेवपरायण उरुगाय गुणोधारा सतां स्युर्हि समागमे आयुर्हरति वे पुंसाम् उद्यन्नस्तं च यन्नसो तस्यर्थे तत्क्षणो नीत उत्तमश्लोकवार्तया तरवः किं न जीवन्ति वस्त्रा किं न श्वसन्त्युतः न खादन्ति न मेहन्ति किं ग्रामपशवो परे षड्विड्वराह उष्ट्रखरे संस्तुतः पुरुषः पशु न यत्कर्णपथोपेतो जातु नाम गदाग्रजः
बीलेबतो रुक्रविक्रमान्ये न शृण्वन् कर्णपुटे नरस्य जिह्वाडसीधार्धुरिके वसूत न चोपगायत्युरुगाय गाथा भारपरं पट्टकिरीटजुष्ट उत्युत्तमाङ्गं न नमेन मुन्दुकं शावो करो नो कुरुतः सपर्यां हरेलसत्काञ्चनकङ्कणो वा बर्हायितो ते नयनेन राणां लिङ्गानि विष्णो न निरीक्षतो ये पादो नृणां तो द्रुमजन्मभाजो क्षेत्राणि नानुव्रजतो हरेः जीवच्छवो भागवताङ्घ्रिरेणुं न जातु मर्त्यो बिलभेतयस्त्यु श्रीविष्णुपद्यामनुजस्तु तुलस्या श्वसच्छवो यस्तु न वेदगन्धं त्वदश्मसारं हृदयं बतेदं यद्गृह्यमाणे हरिनामधेये न विक्रियेताद यदा विकारो नेत्रे जलं गात्ररुहेषु हर्ष अथाभियङ्गमनोनुकूलं प्रभाषसे भागवतप्रधान यदा हवैयासकिरात्मविद्या विशारदो नृपतिं धातुपृष्ठ इति श्रीमद्भागवते महापुराणे पारमहंस्या संहिताया द्वितीयस्कन्धे तृतीयोऽध्यायः। वैयासिके वचस्तनिश्चयात्मन उपधार्य मतिं कृष्णे उत्तरे यस्सतिं विधान् आत्मजाया सुतागार पशुद्रविडबन्धुषु राज्ये चाविकले नित्यं विरूढां ममतां जहो प्राप्रच्छा चेमवेदार्थं यन्मां पृच्छत्सत्तम कृष्णानुभावश्रवणे श्रद्धानो महामनाः संस्था विज्ञाय सन्न्यस्य कर्मत्रैवर्गिकं च यद् वासुदेव भगवती आत्मभावं दृढं गतः समीचीनं वचो ब्रह्मन् सर्वज्ञस्य तवानघ तमो विशिर्यते मह्यं हरे कथयत कथां भूय एव विवित्सामि भगवान् आत्ममाह्या यथेदं सृजते विश्वं दुर्विभाव्य अधीश्वरे यथा गोपायति विभु यथा सञ्छन्द्यते पुनः यायां शक्तिमुपाश्रित्य पुरुशक्ति परपुमान् आत्मानं क्रीडयन् क्रीडन् करोति विकरोति च नूनं भगवतो ब्रह्मन् हरेरद्भुतकर्मण दुर्विभाव्य इवा भाति कविभिश्चापि चेष्टितं यथा गुणास्तु प्रवृते युगपत्क्रमशोऽपि वा बिभर्ति पूरुषस्वेक कुर्वन् कर्माणि जन्मभिः विचिकित्सितमेतन्वे ब्रवीतो भगवान् यथा शाब्दे ब्रह्मणि निष्णान्त परस्मिश्च भवान् खलु इत्युपामन्त्रितो राज्ञा गुणान्नुकथे हरे ऋषिकेशमनुस्मृत्य प्रतिवक्तुं प्रचक्रमे नमः परस्मै पुरुषाय भूयसे स्वदद्भुतस्थाननिरोधलीलया गृहीतशक्तितितयाय देहिना मन्तर्भवाना अनुप्लक्ष्य वर्त्मने भूयो नमः सद्वृजिनच्छिदे सता असम्भवायाखिलसत्त्वमूर्तये पुंसां पुनः पारमहंस्यमाश्रमे व्यवस्थितानाम् अनुमृग्यदाशुषे नमो नमस्ते ऋषभाय सात्वतां विदूरकाष्ठाय मुहुकुयोगिनां निरस्तसाम्यातिशयेन राधसा स्वधामनि ब्रह्मणि रस्यते नमः यत्कीर्तनं यत्स्मरणं यदीक्षणं यदवन्दनं यत्श्रवणं यदर्हणं लोकस्य सद्यो विदुनोति कल्मषं तस्मै सुभद्रश्रवसे नमो नमः विचक्षणा यच्चरणोपसादनात् संगं विदसो भयतो अन्तरात्मनः विन्नन्ति हि गर्भब्रह्मगति गतक्लमास्तस्मै सुभद्रश्रवणसे नमो नमः तपस्विनो दानपरा यशस्विनो मनस्विनो मन्त्रविदस्तु मङ्गला क्षेमं न विन्दति विनां यदर्पणं तस्मै सुभद्रश्रवसे नमो नमः किरातहूणाङ्ग्रपुलिन्दपुल्कसा आभीरङ्का यवनाखसादयः येऽन्ये च पापा यदु आश्रया शुद्ध्यन्ति तस्मै प्रभविष्णवे नमः स एष आत्मात्मवतीश्वर स्त्रयीमयो धर्ममयश्च पोमय गतव्यलीके रञ्जशकादिभिः वितर्क्यलिङ्गो भगवान् प्रसीदतां श्रियः प्रति यज्ञपति प्रजापति धियां पति लोकपति धरापति पतिगतिश्चान्धकवृष्णिसात्वतां प्रसीदतां मे भगवान् सतां पति यदङ्ग्रविध्यानसमाधिधोतया धियानुपश्यन्ति हि तत्त्वमात्मना वदन्ति ते यत्कवयो यथा रुचं स मे मुकुन्दो भगवान् प्रसीदतां प्रचोदिता येन पुरा सरस्वती वितन्वाजस्य सतिं स्मृतिं हृदि स्वलक्षणा प्रादुरभूत् किलास्यत् स मे ऋषभं प्रसीदतां भूते महद्भीर्य इमा पुरो विभु निर्मायशेते यदमूषु पूरुष भुक्ते गुणान् षोडशात्मक
शोलङ्कृष्ट भगवान् वचांसि मे। नमस्तस्मै भगवते वासुदेवाय वेदसे पपुज्ञानमयं सौम्यं यन्मुखाम्बुरुहासवम्। एतदेवात्मभूराजन् नारदाय विपृच्छते वेदगर्भोऽभ्यधात् साक्षात् यदाह हर्यात्मनः। इति श्रीमद्भागवते महापुराणे पारमहंस्या संहिताया द्वितीयो स्कन्धे चतुर्थोऽध्यायः। देवदेव नमस्तेस्तु भूतभावनपूर्वज तद्विजानिज्ञानम् आत्मतत्त्वनिदर्शनं यद्रूपं यदधिष्ठानं यत्तत्सृष्टमिदं प्रभो यत्संस्थं यत्परं यच्च तत्तत्त्वं वद तत्त्वतः सर्वं एतद्भवान् वेद भूतभव्यभवत्प्रभु करामलवदश्विश्वं विज्ञानावसितं तव यद्विज्ञानो यदाधारो यत्परस्त्वं यदात्मकम् एकसृजसि भूतानि भूतेरेवात्ममायया आत्मभावयसे तानि न पराभावयन् स्वयं आत्मशक्तिमवष्टभ्य ऊर्णनाभिरिवाक्लवम् नाहं वेदं परं यस्मिन् न परं न समं विभो नामरूपं गुणे भाव्यं सदसत्किञ्चिदन्यतः स भवान् जरदघोरं यत्तप सुसमाहितः तेन खेदयसे नस्त्वं पराशङ्का प्रयच्छसि एतन्मे पृच्छतः सर्वं सर्वज्ञ सकलेश्वर विजानीहि यथे वेदम् अहं बुद्धेदुशासितः सम्यक् कारुणिकस्येदं वत्सते विचिकित्सितं यदहं चोदितः सौम्यं भगवद्वीर्यदर्शने नानृतं तव तच्चापि यथा मां प्रब्रवीषि भो अविज्ञाय परं मत्त एवावत्त्वं यतो हि मे येदस्वरोचिषा विश्वं रोचितं रोचयाम्यहं यथार्को अग्नि यथा सोमो यथ नक्षग्रहतारका तस्मै नमो भगवते वासुदेवाय धीमहि यन्माया दुर्जयया मां ब्रुवन्ति जगद्गुरुं विलज्जमानया यस्य स्थातो मिक्षापथे मुया विमोहिता विकथ्यन्ते ममाहमिति दुर्धिय द्रव्यं कर्म च कालश्च स्वभावो जीव एव च वासुदेवात् परो ब्रह्मन् चान्योऽर्थोऽस्ति तत्त्वतः नारायणपरा वेदा देवा नारायणाङ्गजा नारायणपरा लोका नारायणपरामखा नारायणपरो योगो नारायणपरं तप नारायणपरं ज्ञानं नारायणपरा गति कस्यापि दृष्टिरीशस्य कूटस्थस्याखिलात्मनः सृज्य सृजामि सृष्टोऽहम् इक्ष्यमेवाभिचोदितः सत्त्वं रजस्तमस् इति निर्गुणस्य गुणास्त्रयः स्थितिसर्गनिरोधेषु गृहीता माया विभो कार्यकारणकर्तृत्वे द्रव्यज्ञानक्रियाश्रया बध्नन्ति नित्यदा मुक्तं मायिनं पुरुषं गुणा स एष भगवान् लिङ्गे त्रिभिरेभिः अधोक्षजः स्वलक्षितगति ब्रह्मन् सर्वेषां मम चेश्वरं कालं कर्म स्वभावं च मायेशो मायया स्वया आत्मन्यदृच्छया प्राप्तं विभूषुरुपादके कालाद् गुणव्यतिकरः परिणामस्वभावतः कर्मणो जन्म महत् पुराधिष्ठाद् अद्भुतं महत्तस्तु विकुर्वाणात् रजसत्त्वोपबृंहितात् तव प्रधानसत्त्वभवद द्रव्यज्ञानक्रियात्मकः सोऽहङ्कार इति प्रोक्तो विकुर्वन् समभूत्रिधा वैकारिकस्तेजसश्च तामसश्चेति यद्भिदा द्रव्यशक्ति क्रियाशक्ति ज्ञानशक्तिरिति प्रभो तामसादभिभूतादे विकुर्वाणाद् भुनन्नभः तस्य मात्रा गुणशब्दो लिङ्गं यद्द्रष्टदृश्चयो नभसो विकुर्वाणात् भूतस्पर्शगुणो निलः परावान्यशब्दवांश्च प्राण ओजसहो बलं वायोरपि विकुर्वाणात् कालकर्मस्वभावतः उदपद्यत्तेजो वै रूपवत्स्पर्शशब्दवत् तेजस्तु विकुर्वाणात् आसीदम्भोरसात्मकं रूपवत्स्पर्शवाच्चम्भो घोषवच्च परान्वयात् विशेषस्तु विकुर्वाणात् अम्बसो गन्धवान्भुत परानव्यादरसस्पर्श शब्दरूपगुणान्वितः वैकारिकान् मनोजग्ने देवा वैकारिकादश दिग्वातार्कप्रचेतोष्वि वह्नि इन्द्रोपेन्द्रमित्रका तेजसा तु विकुर्वाणात् इन्द्रियाणि दशाभवन् ज्ञानशक्ति क्रियाशक्ति बुद्धि प्राणश्च तेजसो श्रोत्रं तद्घ्राणदृग्जिह्वा वाग्मेधो मेढ्राङ्घ्रिपायव यदेते संगता भावा भूते इन्द्रियमनोगुणा यदायतननिर्माणे न शेको ब्रह्मवित्तम तदा संहत्य चान्योन्यं भगवत्शक्तिचोदिता सदा सत्त्वम् उपादाय चोभयं सद्रुद्रदः वर्षपूगसहस्रान्ते तद्दण्डमुन्दकेशयं
कालकर्म स्वभावस्थो जीवो जीवम जीवयेत् स एव पुरुषस्तस्मात् दण्डं निर्भिद्य निर्गत सहस्रो वह्निवाद् सहस्रानन शीर्षवान् यस्य आह्वाये लोकान् कल्पयन्ति मनीषिणः कट्यादिभिरजः सप्तोद्वं जगनादिभिः पुरुषस्य मुखं ब्रह्म क्षत्रमेतस्य बाहव उर्वो वैश्यो भगवतः पदभ्या शूद्रोऽभ्यजायत भूलोककल्पितपद्भ्या भुवर्लोकस्य नाभितः हृदा स्वलोक उरसा महर्लोको महात्मनः ग्रीवाया जनलोकश्च तपोलोकस्तदद्वयात् मूर्धभिः सत्यलोकस्तु ब्रह्मलोकः सनातनः तत्कट्याचातलं क्लुप्तम् उरुभ्यां वितलं विभो जानुभ्यां सुतलं शुद्धं जङ्गाभ्यां तु तलातलं महातलं तु गुल्फाभ्यां प्रपदाभ्यां रसातलं पातालं पादतलत् इति लोकवयपुमान् भूलोककल्पितपद्भ्यां भुवर्लोकस्य नाभितः स्वर्लोककल्पितो मूर्ध्ना इति वा लोककल्पनाम्। इति श्रीमद्भागवते महापुराणे पारमहंस्या संहिताया द्वितीयाध्याये पंचोऽध्यायः। वाचां वह्निमुखं क्षेत्रं छन्दसां सप्तधातव हव्यकव्यामृतान्नानां जिह्वा सर्वरसस्य च सर्वासूनां च वायुश्च तन्नासे परमवाये अश्विनौषधीनां च घ्राणो मोदप्रमोदयो रूपाणां तेजसां चक्षु दिवः सूर्यस्य चाक्षिणी कर्णो दिशा च तीर्थानां श्रोत्रमाकाशशब्दयो तद्गात्रं वस्तुसाराणां सौभगस्य च भाजनं त्वगस्य स्पर्शवायुश्च सर्वमेतस्व चैव हि रोमाण उद्भिज्जातीनां यैवा यज्ञस्तु संवृतः केशाश्मश्रूनखस्यान् शीलालोहा प्रविद्युतां बाहवो लोकपालानां प्रायश क्षेमकर्मणां विक्रमो भूर्भुवस्वश्च क्षेमश्च शरणश्च सर्वकामवरस्यापि हरेश्चरण आस्पदम् अपां वीर्यस्य सर्गस्य पर्जन्यस्य प्रजापते पुंसश्चिष्ण उपस्थश्चु प्रजात्यानन्दनिवृते पायुर्यमस्य मित्रस्य परिमोक्षस्य नारद हिंसाया निरुते मृत्यो निरयस्य गुदस्मृतः पराभूते अधर्मस्य तमश्चापि पश्चिम नाड्यो नदीनां तु गोत्राणाम् अस्ति संहति अव्यक्तरससिन्धूनां भूतानां निधनस्य च उदरं विदितं पुंसो हृदयं मनसपदं धर्मस्य महतुभ्यं च कुमाराणां भवस्य च विज्ञानस्य च सत्त्वस्य परस्यात्मापरायणम् अहं भवान् भवश्चेतत् इमे मुनयोऽग्रजा सुरासुरनगा नागा खगा मृगसरिसृपा गन्धर्वाप्सरसो यक्ष रक्षो भूतगणोरगा पशव पितरसिद्धा विद्याद्याश्चारणाद्रुमा अन्येश्च विविधा जीवा जलस्थलनभोकस ग्रहक्षदेकतारान् तडितस्तन इत्यनव सर्वपुरुष एवेद भूतं भव्यं भवञ्च यत् एतेनमावृतं विश्वं वीतस्तिमधितिष्ठति स्वदिष्ठ्यं प्रवदन् प्राणो बहिश्च वृतत्यप्यसो एवं विराजं प्रत्यम्बर्हि पुमान् सोऽमृतस्याभयस्येषो मर्त्य अन्नं यदज्ञतात् महिमेष ततो ब्रह्मन् पुरुषस्य दुरत्यय पादेषु सर्वभूतानि पुंसस्थितिपदो विदु अमृतं क्षेमभयं त्रिमूर्ध्नोधायि मूर्धसु पादास्त्रो बहिश्वास अन्नप्रजानाय आश्रम अन्तत्रिलोक्यास्त्वपरो गृहमेधो बृहद्व्रत श्रुतिविच्चक्रमे विश्वन् शासनानशने उभो यद विद्या च पुरुषस्तुभयाश्रय यस्मात् अण्डं विराट् जज्ञे भूतेन्द्रियगुणात्मकः तद्द्रव्यवत्यगाद विश्वं गोभिः सूर्य इतापवान् यदास्यदाभ्या नलिदादहमास महात्मनः नाविदं यज्ञसंभारान् पुरुषा वैराद्रते तेषु यज्ञस्य पशवः सवनस्पतयः कुशा इदं च देवयजनं कालश्चोर्गुणान्वितः वस्तुन्यौषधय स्नेहा रसलोह मृदो जलं रुचो यजुषिसामहनि चातुर्होत्रं च सत्तमं नामधेयानि मन्त्राश्च दक्षिणाश्च व्रतानि च देवतानुक्रमकल्प संकल्पस्तन्त्रमेव च गतयो मतयश्रद्धा प्रायश्चित्तं समर्पणम् पुरुषा वैवैर्हेते संभारा संवृता मया इति संवृतसंभार पुरुषावयवैरहं तमेव पुरुषं यज्ञं तनेवायजमेश्वरं ततस्ते भ्रातर इमे प्रजानां पदयो नव अयजन् व्यक्तमव्यक्तं पुरुषं सुसमाहिताः ततश्च मनवः काले ईजीरे ऋषयो परे पितरो विबुधा दैत्या मनुष्या क्रतुभिः विमुं नारायणे भगवती तदिदं विश्वमाहितं गृहीतं मायो ऋगुण सर्वदा वगुणस्त्वतः सृजामि तन्नियुक्तोऽहं हरो हरति तद्वश
विश्वं पुरुषरूपेण परिभाति त्रिशक्तिदृक् इति ते विहितं तात यथेदम् अनुपृच्छसि नान्यभगवत् किञ्चित् भाव्यं सदा सदात्मकम् न भारती मेऽङ्गं मृषोपलक्ष्यते न वे क्वचिन्मे मनसो मृषा गति न मे ऋषिकाणि पतन्त्य सत्पथे यन्मे यद्रोत्कण्ठ्यवता धृतो हरि सोऽहं समां नायमयस्तपोमय प्रजापतीनां विवन्दितः पति आस्थाय योगं निपुणं समाहित स्तम्नाद्य गच्छं यतः आत्मसम्भव नतोऽस्म्यहं तच्चरणं समीयुषां भवच्चिदं स्वस्त्ययनं सुमङ्गलम् यो आत्ममाया विभं स्वपर्यगाद् यथा नभस्वान्तमथा परे कुत नाहं न यूयं यदृता गतिं विदु न वामदेव किमुता परे सुरा तन्माया मोहितबुद्धिरवस्थितं विनिर्मितं चात्मसमं विचक्ष्महे यस्यावतारकर्मणि गायन्ति यस्मादयः नायं विदन्ति तत्त्वेन तस्मै भगवते नमः स एष आद्यपुरुषकल्पे कल्पे सृजत्यजः आत्मा आत्मन्य आत्मात्मानं संयच्छति च पाति च विशुद्धं केवलं ज्ञानं प्रत्यक् समगवस्थितं सत्यं पूर्णमनाद्यन्तं निर्गुणं नित्यमद्वयं ऋषे विदन्ति मुनयः प्रशान्तात्मेन्द्रियाशया यदा तदेवासत्तर्के स्थिरीधोधि विप्लुतम् अद्योऽवतारपुरुषः परस्य कालस्वभावसदसन्मनश्च द्रव्यं विकारो गुण इन्द्रियाणि विराट् स्वराट् स्थास्नुचरिष्णुभुम्न अहं भवो यज्ञ इमे प्रजेश दक्षादयो ये भवदादयश्च स्वलोकपाला खगलोकपाला नृलोकपाला तल्लोकपाला गन्धर्वविद्याधरचारणेश ये यक्षरक्षो गणागनाथा ये वा ऋषीणां वृषभा पितॄणां धित्तीन्द्रसिद्धेश्वर दानवेन्द्र अन्ये च ये प्रेतपिशाचभूत कुष्माण्डयादो मृगपक्षधीशा यत्किञ्चित् लोके भगवन्महस्व दोजस्सहस्वद् बलवत्क्षमावत् श्रीह्रीविभूत्यात्मवद्भृणार्णं तत्त्वं परं रूपवदस्वरूपं प्राधान्यतो यानृशं मामनन्ति लीलावतारान् पुरुषस्य भुम्न आपीयतां कर्णकषाय शोषा ननुक्रमिष्येत इमान् सुवेशान् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे षष्ठोऽध्यायः। यत्रोद्यतक्षितितलोद्धरणाय बिभ्रत् क्रौडीन्तनु सकलयज्ञमयीननन्त अन्तर्महार्णव उपागतमादिदैत्यं तं दंश्रयाद्रीमिव वज्रदोरुददार जातो रुचेरजनयन् सुयमानसुयज्ञ आकूति सुनरमरारथं दक्षिणायां लोकत्रयस्य महती महदद्यदार्तिं स्वायम्भुवेन मनुना हरिरित्यनुक्त जग्ने च कर्दमगृहे द्विजदेवहूत्या स्त्रीभिः समं नवभिरात्मगतिं स्वमात्रे ऊचे हि आत्मशमलं गुणसङ्कपङ्क तस्मिन् विधूय कपिलस्य गतिं प्रपेदे अत्रेऽप्यभिकाङ्क्षत आहतुष्टो दत्तो मयाहमिति यद्भगवान् सदत्त यत्पादपङ्कजपरागपवित्रदेहा योगद्दिमापुर्मयि यदुह्येह याद्या तप्तं तपो विविधलोकस्य सृक्षयामे आदोसनात् स्वतपसश्चतुसो ननुभूत प्राक्कल्पसम्प्लवविनिष्टमिहात्मवत्तत्त्वं सम्यक् जगाद्मुनयो यदचक्षरात्मनं धर्मस्य दक्षदुहित यज्जनिष्ठमूर्त्या नारायणो नर इति स्वतः प्रभाव दृष्ट्वात्मनो भगवतो नियमावलोपं दिव्यस्तरङ्गपृतना घटितुं न शेको कामं दहन्ति कृतिनो ननु रोषदृष्ट्या रोषं दहन्तमुदते दहन्ति असह्यं सोऽयं यदन्तरमलं प्रविशन् बिभेति कामः कथं नु पुनरस्य मनष्टहेत विद्यस्वजो इति पत्रिभिरन्दिराग्नो बालोऽपि सन्नुपगवस्तपसेवनानि तस्मादाध्रुवगति गृणते प्रसन्नो दिव्यास्तुवन्ति मुनयो यदुपर्यधस्तात् यद्वेनमुत्पथगतं विरवाक्यवज्र विप्लुष्टपौरुषभगं नियते पतन्तं त्रात्वार्थितो जगति पुत्रपदं च लेभे दुग्धावसूनि वसुधा सकलानि येन नाभेरसा वृषभ आससुदेवि सूनु यो वेचचार समुद्रजडयोगचर्यां यत्पारमहंस्य ऋषयः पदमानन्ति स्वस्थप्रशान्तकरणपरिमुक्तसङ्ग सत्रेमवास भगवान् हयशीर्षाथो साक्षात् स यज्ञपुरुषस्तपनीयवर्ण छन्दोमयो मखमयोऽखिलदेवतात्मा
वाचो बभूवुर्षतीश्वसतोऽन्यनस्त मत्स्यो युगान्तसमये मनुनोपलब्ध क्षोणीमयो निखिलजीवनिकायकेत विस्रंसितान्नुरुभुते सलिले मुखान्मे आदाय तत्र विजहारः देवेदमार्ग क्षीरोदधावरदानयुथपाना मुत्मन्मथज्ञामृतलब्ध्यादिदेव पृष्ठेन कच्छपवपुर्विदधारगोत्रं निद्राक्षणोद्रिपरिवर्तकषाणकण्डो त्रैविष्टपोरुभयहासनृसिंहरूपं कृत्वा भ्रमद्भ्रुकुटिदंशकरालवक्त्रं नेत्रीद्रमाशुभदयाभितप्तमारा दूरो निपात्य विददारनखे स्फुरन्तम् अन्तः सरस्युजुब्रलेपदे गृहीतो ग्राहेण युथपति अम्बुजहस्त आर्त आहेद आदिपुरुषाखिललोकनाथ तीर्थश्रवश्रवणमङ्गलनामधेय श्रुत्वा हरिस्तमरणार्थिनमप्रमेय चक्रायुधपतगराजभुजाधिरूढ चक्रेण नक्रवदनं निपियट्य तस्मा रस्वे प्रगुह्य भगवान् कृपयोज्जहार ध्यायान् गुणैरवरजोऽप्यदीते सुतानां लोकान् विचक्रमिमादि यदाधियज्ञं क्ष्मां वामनेन जगृहे त्रिपदश्चलेन याच्चामृते पथि चरन् प्रभुवेन चाल्य नार्थो बले उरुक्रमपादशोच मापशिखा द्रुतवतो बुधिदात्यं यो वै प्रतिष्ठमुतेन चिकीर्तनन्य आत्मानमङ्गशिरसा हरये विमाने तुभ्यं च नारदशुषं भगवान् विरुद्ध भावेन साधु परितुष्ट उवाच योगं ज्ञानं च भागवतमात्मस्ततत्त्वदीपं यद्वासुदेव शरणाविदुरञ्जसैव चक्रं च दिक्ष्वविहितं दशसु स्वतेजो मन्वन्तरेषु मनवंशधरो बिभर्ति दुष्टेषु राजसुदमं विदधात् स्वकीर्ति सत्ये त्रिपुष्ट उशतिं प्रथयच्चरित्रे धन्वन्तरिश्च भगवान् स्वयमेव कीर्ति नाम्ना नृणां पुरुरुजारुज आशुहन्ति यज्ञे च भागवमृतायुरुन्ध आयुश्च वेदमनुशास्त्यवतीर्यलोके क्षत्रं क्षयाय विधिनोपबृहन्महात्मा ब्रह्मं दृगुज्जितपथं नरकार्तिलिप्सु उद्वन्तसावनिकण्टकमुग्रवीर्यं त्रिसप्तकृत्वा उरुधारपरश्वधेन अस्मत्प्रसादमुसुमुखं कलया कलेश इक्ष्वाकुवंश अवतीर्य गुरोनिदेशे तिष्ठन् वनं सदयितानुवजं माविवेश यस्मिन् विशुद्ध दशकन्धर आर्तिमार्चन् यस्मा अदादुदुरिढं भयाङ्गवेपो मार्गं स्वपद्यरिपुरं हरवद्विदक्षो दूरे स्थितम् अधितरोष सुषूर्णदृष्ट्या तादप्यमानकमनोकनगं चक्र वक्षस्थलस्पर्शरुग्णमहेन्द्रवाह दन्ते विडम्बिजकुब्जकोश उडहासं सद्यो सुभिः सह विनेदिषुदारहर्तु विस्फुर्जिते धनुष उच्चतोऽधिसैन्ये भूमे सुरे तव रुथ विमर्दिताया क्लेशव्यवाय कलयासीत कृष्णकेश भूमे सुरेतरवरूथ विमर्दिताया क्लेशव्ययाय कलयासित कृष्णकेश जातः करिष्यति जनानुपलक्ष्य मार्ग कर्माणि चात्ममहिमो अनिबन्धनानि तोकेन जीवहरणं यदुलौकिकाया स्त्रैमिस्तिकं यदा षटकटो प्रवृत्त यद्हृङ्गतान्तर्गते यदि विस्पृशो वा उन्मूलनं त्रिदरजार्जुनयोर्न भाव्यं यद्वे व्रजे व्रजपशुन् विशतोऽयपीथान् पालासजून् अनुग्रहदृष्टिवृष्ट्या तच्छुद्धये अतिविषवीर्यलोलजिह्व उच्चाटयिष्दुरगं विहरन् हृद्यां तत्कर्म दिव्यमिदयन्निशिनिशयानं दावाग्निनाशुचिवने परिदह्यमाने उन्निष्वपि व्रजमतोऽशिलाकालं नेत्रे पिधाय सबलोदिगम्य वीर्य गृहीत यदुबन्धमनुष्यमाता शुल्बं सुतस्य पुष्यमाति यद्धूततो वदने भुवनानि गोपी संवीक्ष्य शङ्कितमान प्रबोधिदासीत् नन्दं च मोक्ष्यति भयाद् वरुणस्य पाशात् गोपान् बिलेषु पिहितान् मयसूनुनाश्च आह्लान् पृतं निशितशयानवतिष्ठमेण लोकं विकुण्ठमुपनेष्वि गोकुलस्म गोपे मखे प्रतिहते व्रज विप्लवाय देवे विवर्षि पशून् कृपयाधिरक्षु धर्तोच्छिलग्रमिव सप्तदिनानि सप्त वर्षो महीधमनघेलकरे सलीलं क्रीडन् वशे निशिनिशाकररश्मिगौर्यां रासोन्मुखकलपदायितमूर्छितेन उद्दीप्ततस्पररुजां व्रजबुद्धधूना हर्तु हरिष्यति शिरोधनदानुगस्य ये च प्रलम्बखरदुष्करिष्टं मल्लेव कंसयवनापुजकौण्ड्रकाद्य अन्यश्च शाल्वपिलकश्च कन्दवक्त्र सप्तोक्षशम्बरविदूतरुक्मिमुख्या ये वामृधे समितिशालिन आच्चताप
काम्बोजमत्स्य कुरुकेकय सुञ्जयाद्या यास्यन्ते दर्शनमलं बलमार्थभीमं व्याजाह्येन हरिणा निलयं तदीयं कालेन मिलितधियां वृष्णनॄणां स्तोकायुषां स्वनिगमो बत दुरापार आविर्हितस्त्वनुगं हि सत्यवत्यां वेदद्रुमं विटपशो विभजन्निषि स्मम् देवद्विषा निगमवर्त्मनि निष्ठतानां पुर्भीमयेन विहिताभिरदर्शतुर्भिः लोकान्धनां मतिविमोहनमति प्रलोभं वेषं विदाय बहुभास्वर औपधर्म्यं यह्यादिलेष्यपि सता न हरे कथा स्युः पाखण्डिनो द्विज्जना वृषला नृदेवा स्वाहा स्वधा वषडिति स्म गिरो न यत्र शास्ता भविष्यति कले भगवान् युगान्ते सर्गे तपोहं ऋषयो न वै प्रजेशा स्थाने च धर्ममखवन् मरवानीशा अन्ते त्वधर्मरमनुर्वशा सुराध्या माया विभूत इमा पुरुषक्तिभाज विष्णोन्वीर्यगणकतमोर्हतीह यः पार्थिवान्यपि किवि विमटे रजांसि कस्मभ्यस्वरः सा त्रिपुष्टं यस्मात् त्रिसाम्य सदुनागुरुकम्पयानं नान्तं विदाम्यहमि मनुजोग्रजास्ते मायाबलस्य पुरुषस्य कुतो परे ये गायन् गुणान् दशशतान् आदिदेव शेषोऽधुनापि समवस्यपि नास्य पारं येषां स एव भगवान् दयनेदनन्तः सर्वात्मनाश्रितपदो यदि निर्व्यकिल्यम् ते दुस्तरामतितरन्ति च देवमायां नैषां ममाहमिति धी श्वशुगालपक्षे वेदाहमङ्गपरमस्य हि योगमायां यूयं भवश्च भगवान् तदेत्यवर्य पत्नी मनोच मनुजा तदात्मजाश्च प्राचीनबर्हिभुरग इतद्ध्रुवश्च इक्ष्वाकुरेल मुचुकुन्दविदेहगाधि अद्वम्बरीशसगरागयदाहृदाद्या मान्धात्रलर्कशतधन्वन्ति देवा देवव्रतो बलिरुत्तयो दिलीप सौभर्युतः शिबिदेव लपिप्पिलाद सारस्वतोद्दवपराशरभूषेण येन्ये विभीषणहनूदीपदत्त पार्थाष्टि एषणविदूरश्रुतदेववर्या ते वै विदन्ति तिरन्ति च देवमायां स्त्रीशूद्रहूणशबरा अपि पापजीवा यद्यद्भूतक्रमप्रयाणशीलशिक्षा स्थिर्यग्जना अपि किमूषुतधारणा ये सश्वन् प्रशान्तमभयं प्रतिबोधमात्रं शुद्धं समं सदसतः परमात्मतत्त्वं शब्दो न यत्र पुरकारक्वान् क्रियार्थो मायापरेत्यभिमुखे च विलज्जमाना तत्त्वै पदं भगवतः परमस्य पुंसो ब्रह्मेति यद्विदुरजस्रसुखं विशोकं सङ्गृह्ण्यमे यतो यमकर्तहेतिं जह्वूस्वराडिव विपानखदित्रमिन्द्र सश्रेयसामपि विभो भगवान् यतोऽस्य भावस्वभावविहितस्य सतः प्रसिद्धिः देहे स्वधातु विगमे विशिर्यमाणे वेयोमयेत तत्र पुरुषो न विशर्यधीत सोऽयं ते विहितस्तात भगवान् विश्वभावन समासेन हरेन्नान्यत् अन्यस्मान् सदच्चयत् इदं भागवतं नाम यन्मे भागवतोतितं सङ्ग्रह्योऽयं विभूतीनां त्वमेदं विपुलीकुरु यथा हरो भगवती नॄणां भक्ति भविष्यति सर्वात्मन्यखिलाधारे इति सङ्कल्प्य वर्णय मायां वर्णयतो मुष्यम् ईश्वरस्नानुमोदत शृण्वच्छ्रद्धया नित्यं मायात्मना मुह्यति इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे ब्रह्मनारदसंवादे सप्तमोऽध्यायः। ब्रह्मणा चोदितो ब्रह्मन् गुणाख्याने गुणस्य च यस्मै यस्मै यथा प्राह नारदो देवदर्शन एतद्वेदितुमिच्छामि तत्त्वं वेदविधाम्बर हरेरद्भुतवीर्यस्य कथा लोकसुमङ्गला कथयस्य महाभाग यथाहमखिलात्मनि कृष्णे निवेश्य निस्सङ्ग मनस्तक्षे कलेवरं शृण्वतश्रद्धया नित्यं गृणतश्च स्वचेष्टितं कालेन नातिदीर्घेण भगवान् विशते हृदि प्रविष्टकर्णरन्ध्रेण स्वानां भावसरोरुहं धुनोति शमलं कृष्ण सलीलस्य यथा शरत् धौतात्मा पुरुषकृष्ण पादमूलं न मुञ्चति मुक्तः सर्वपरिक्लेश पान्थ स्वशरणं यथा यद धातुमतो ब्रह्मन् देहारम्भोऽस्य धातुभिः यदृच्छया हेतुना वा भवन्तो जानते यथा आसीद् यदुतरात् पद्मं लोकसंस्थानलक्षणं यावानयं वै पुरुष यत्तावते पृथक् तावान् साविति प्रोक्तं संस्थावयवानिव अजसृजति भूतानि भूतात्मा यदनुग्रहात् ददृशे येन तद्रूपं नाभि पद्मसमुद्भव स चापि यत्र पुरुषो
विश्वस्थित्युद्भिवाप्ययः मुक्त्वा आत्ममायां मायेश शेते सर्वगुहाशयः पुरुषावयवे लोका सपाला पूर्वकल्पिता लोके रमुष्यवया सपालैरीति सुष्ठुम यावान् कल्पो विकल्पो वा यथा कालो नुमीयते भूतभव्यभवच्छब्द आयुर्मानं च यत्सतः कालस्यानुगतिर्यातु लक्षण्ये लण्विबृह्यपि यावत्यः कर्मकतयो यादृशे द्विजसत्तम यस्मिन् कर्म समावायो यथा हीनापगृह्यते गुणानां गुणिना चैव परिणामम् अभीप्सितां भूपालालककुब्जव्यो ग्रहनक्षत्रभूभृतां सरित्समुद्रद्वीपानां सम्भवश्चेतकोदशां प्रमाणमण्डकोशस्य बाह्याभ्यान्तरभेदत महतां चानुचरितं वर्णाश्रमविनिश्चयः युगानि युगमानं च धर्मो यश्च युगे युगे अवतारानुचरितं यदाश्चर्यं तमं हरे नृणां साधारणो धर्म स विशेषश्च यादृशं श्रेणीनां राजर्षीणां च धर्मकृच्छेषु जीवतां तत्त्वानां परिसङ्ख्येनां लक्षणहेतुलक्षणं पुरुषाराधनविधि योगस्याध्यात्मिकस्य च योगे ऐश्वर्यं गतिलिङ्गभगस्तु योगिनां वेदोपवेदधर्माणाम् इतिहासपुरायणो सम्प्लवं सर्वभूतानां विक्रमः प्रतिसङ्गम इष्टार्पूतस्य काम्यानां त्रिवर्गस्य च यो विधि यश्चानुशाहिना सर्ग पाखण्डस्य स्वभावतः आत्मनो बन्धमोक्षश्च व्यवस्थानं स्वरूपतः अथात्मतन्त्रो भगवान् विक्रीड्यात्मा मायया विसृज्य यथा माया मुदास्ते साक्षिवद्विभु सर्वमेतच्च भगवन् पृच्छ क्षेमेनुपूर्वश तत्त्वतो अर्हसि उदाहर्तु प्रपन्नाय महामुने अत्र प्रमाणं हि भगवान् परमेष्टि यथात्मभू परे चेहानुतिष्ठन्ति पूर्वेषां पूर्वजे कृतं न मे सवपर्यायन्ति ब्रह्मा ब्रह्मन्ननशनादमि न मे सनपरायन्ति न मे सवपरायन्ति ब्रह्मन्नशनादमि पीबत्तोच्युतपीयूष अन्यत्र कुपिताद्विजात् स उपामन्त्रितो राज्ञा कथायामिति सम्पते ब्रह्मरातो वृषं प्रीतो विष्णुरातेन संसदि प्राह भागवतं नाम पुराणं ब्रह्मसंहितं ब्रह्मणे भगवत्प्रोक्तं ब्रह्मकल्प उपागते यत्तत्परीक्षितद्ब्रह पाण्डुनामम् उपृच्छति आनुपूर्वेण तत्सर्वम् आख्यातुम् उपचक्रमे इति श्रीमद्भागवते महापुराणे पारमहंस्यसंहिताया द्वितीयस्कन्धे प्रश्नविधि नाम 8ोऽध्यायः। आत्ममायामृते राजन् परस्यानुभवात्मनः न घटेतार्थसम्बन्धः स्वप्नद्रष्टुरिवाञ्जसा बहुरूप इवा भाति मायया बहुरूपया रममाणो गुणेश्वास्य महमाहमिति मन्यते यर्हि वावमहिम्नि स्वे परिस्मिन् कालमाययौ रमेतगतसम्मोह त्वक्योदास्ते तदोभयम् आत्मतत्त्वविशुद्ध्यर्थं यदाह भगवानृतं ब्रह्मणे दर्शयन् रूपं यवकेलीकवृदादृतः स आदिदेव जगतां परो गुरु स्वदिश्यमास्थाय शुश्रूषयेक्षत तां नाद्यगच्छदृशमत्तसम्मतां प्रपञ्चनिर्माणविधिर्यया भवेत् स चिन्तयन्द्रक्षरमेकदाम्भ स्यूरुक्षणो द्विगदितं वचो विभु स्पृशेतु यच्छोडशमेकवीशं निशित्कञ्चनां नृप यद्धनं विदु निशम्य तद्भक्तृदिदक्षया दिशो विलोक्य तत्रानिदपश्यमान स्वदिश्यमास्थाय विमृश्य तद्धितं तपुस्यपादिष्ट इवादधे मनः दिव्यं सहस्राब्दममोघदर्शनो जितानिलात्मा विजिगो भवेन्द्रियः अतप्यस्माखिललोकतापन तपस्य पीयास्तपतां समाहित तस्मै स्वलोकं भगवान् सभाजित सन्दर्शयामास परं न यत्परं स्वपेकसक्लेशविमोहसाध्वं सद्रष्टवद्भिः विदृष्टुं प्रवर्तते तस्य रजस्तमस्तयो सत्त्वं च मिश्रं च न कालविक्रमं न यत्र माया किमुतापहरे हरे
रनुव्रता यत्र सुरार्चिता श्यामावदाता शतपत्रलोचना पिशङ्गवस्त्रा सुरुच सुपेशस सर्वे च दुर्बाह उन्मीषन्मणि प्रवेकनिष्काभरणा सुवर्चस प्रवालवैदूर्यं मृणालवर्चस परिस्फुरत्कुण्डलमौलिनमालिन भ्राजिष्णुभिर्यपरितो विराजते लसिद्विमानावलिभिः महात्मनां विद्योतमानप्रमदोत्तमाद्युभिः सविद्युदभरावलीभिः यथा नभ श्रीयत रूपिण्य उग्रादयोपादयो करोति मानं बहुधा विभूतिभिः प्रेङ्खं श्रिता या कुसुमाकरानुगे विगीयमाना प्रियकर्म गायति ददर्श तत्राखिलसात्वतां पतिं श्रियः पतिं यज्ञपतिं जगत्पतिं सुनन्दनन्दप्रवहार्हणादिभिः स्वपार्षदमुख्ये परिसेवितं विभुं भ्रूत्यप्रसादाभिमुखं दृगासवं प्रसन्नहासारुणलोचनाननं किरीटिनं कुण्डलिनं चतुर्भुजं पीताम्बरं वक्षसि लक्षितं श्रिया अद्यर्हणीयासनमास्थितं परं वृत्तं चतुष्षोडश पञ्चशक्तिभिः युक्तं भगे स्वेरित तत्र चाध्रुवे स्वे एव धामन रममाणमीश्वरं तदर्शाह्लादपरिप्लुतोऽन्तरो रश्चित्तनु प्रेमभराश्रुलोचन न नाम पादाम्बुजमस्य विश्वसृक् यत्पारमहंसेन यथाधिगम्यते तं प्रीयमाणं समुपस्थितं तदा प्रजाविसर्गे निजुशासनार्हणम् बभाष इत्सित्स्मितशोचिषा गिरा प्रियः प्रियं प्रीतमनाकरे स्पृशन् त्वयाहं तोषितसम्यक् वेदगर्भ शुश्रूषया चिरं भृतेन तपसा दुस्तोषकूटयोगिनां वरं वरय भद्रं ते वरेशं माभिवाञ्छितं भद्र ब्रह्मश्रेयं परिश्राम पुंसो मद्दर्शनावधि मनीषितानुभावोऽयं मम लोकावलोकनं यदुपश्रुत्यर्हसि चकर्थं परमं तपं प्रदादिष्ट्यं मया तत्र त्वयि कर्म विमोहने तपो मे हृदयं साक्षात् आत्माहं तपसो नग सृजामि तपसे वेदं ग्रसामि तपसा पुनः बिभर्मि तपसा विश्वं वीर्यं मे दुश्चरं तपः भगवन् सर्वभूतानाम् अध्यक्षो अवस्थितो गुहां वेद यपतिरुद्धेन प्रज्ञानेन चिकीर्षितम् तथापि नाथमानस्य नाथनाथेनाथितं परावरे यथा रूपे जानीयाते त्वरूपिण यथात्ममायायोगेन नानाशक्त्युपबृंहितं विलुप्पन् विसृजन् गृह्णन् बिभ्रद् आत्मनमात्मना क्रीडस्य मोघसङ्कल्प ऊर्णनाभिर्यथोद्गुणते तथा तद्विषया देहि मनीषां मयि माधव दगच्छिक्षितमहं कर्वाणि यतन्द्रित नेहमानप्रजासर्गं बध्येयं यदनुग्रहान् यावत् सखा सख्युर्वेशते कृत प्रजाविसर्गे विभजामि भोजनम् अविक्लवस्ते परिकर्मणि स्थितो मामे समुन्नतमदोजमानिन ज्ञानं परमगुह्यं मे यद्विज्ञानसमन्वितं सरहस्य तदङ्गं च गृहाण गदितं मया यावानहं यथा भावो यद्रूपं गुणकर्मक यथैव तत्त्वविज्ञान अस्तु ते मदनुग्रहात् अहमेवासमेवाग्रे नान्यद्यत् सदसत्परं पश्चादहं यदेच्छच्च यो वशिष्येत सोऽस्म्यहं हृदयर्थं यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यादात्मनो माया यथा अभसो यथा तम यथा महान्ति भूतानि भूतेषु चावचेष्वतु प्रविष्टानि तथा तेषु न तेष्वहम् एतावदेव जिज्ञास्यं तत्त्वजिज्ञासुनात्मनः अनन्वयव्यतिरेकाभ्यां यत स्यात् सर्वत्र सर्वत्र एतन्मत्तं समादिष्टं परमेण समाधिना भवान् कल्पविकल्पेषु न विमुह्यति कर्हिचित् सम्प्रदिश्ये वचमनो जनानां परमेष्टिनं पश्यस्तस्य तद्रूपमात्मनो न्यरुणद्धरिः अन्यत्यहिते इन्द्रियार्थाय हरये विहिताञ्जलि सर्वभूतमयो विश्वं ससर्जेत् स पूर्ववत् प्रजापति धर्मपति एकदा नियमान् भद्रं प्रजानाम् इच्छन्नान् तिष्ठन् स्वार्थकाम्यया तं नारद प्रियतमो रिक्तादानामनुव्रतः शुश्रूषमाणशीलेन पृष्ठेन दवेन च मायां विविदिशन् विष्णो मायेशस्य महामुनिः महाभागवतो राजन् पीतरं पर्यतोषयन् तुष्टं निशाम्य पितरं लोकानां प्रपितामहं देवर्षि परिप्रच्छन्न भवान् यन्मानुवृच्छति तस्मा इवं भगवान् भागवतं पुरुषं दशलक्षणम्
प्रोक्तं भगवता प्राह प्रीतपुत्राय उत्कृत तस्मा इदं भागवतं पुराणं दशलक्षणं नारदप्राह मुनये सरस्यात्तटे नृप ध्यायते ब्रह्मपरमं व्यासाय अमिततेजसे यदुत्ताहं त्वया पृष्टो वैराजात् पुरुषादिदं यथासीत् तदुपाख्यास्ये प्रश्नानन्या च कृच्छनः इति श्रीमद्भागवते महापुराणे पारमहंस्या संहिताया द्वितीयस्कन्धे नवमोऽध्यायः। अत्र सर्गो विसर्गश्च स्नानं पोषणमुत्तय मन्वन्तरेशानुकथा निरोधो मुक्तिराश्रयः दशमस्य विशुद्ध्यर्थं नवानामिह लक्षणं वर्णयन्ति महात्मानः श्रुतेनार्थेन चारसा भूतमात्रेन्द्रियाधीया जन्मसर्ग उदाहरत ब्रह्मणो गुणवैषम्यात् विसर्ग पौरुषस्मृतः स्थिति वैकुण्ठविजय पोषणं तदनुग्रह मन्वन्तराणि सद्धर्म उदय सर्वकर्मवासना अवतारानुचरितं हरेस्याष्टानुवर्तिनां सतामीशकथा प्रोक्ता नानाख्यानोपरोहिता निरोधस्यानुशयनम् आत्मनः शक्तिभिः मुक्तिः हित्वा अन्यथारूपं स्वरूपेण व्यवस्थितिः आभासश्च निरोधश्च यच्चाद्यवसीयते स आश्रयः परब्रह्म परमात्मेति शब्यते यो आध्यात्मिकोऽयं पुरुष सोऽसावेवादिदैविकः यस्तत्रोभयविच्छेद पुरुषो यदि भौतिकः एकमेकतराभावे यदा नोपलभामहे त्रितयं तत्र यो वेद स आत्मा स्वाश्रयाश्रय पुरुषो यण्ड निर्विध्यं यदा सो स विनिर्गत आत्मनो यनवच्छिन्न उपाश्यत् साक्षिशुचिः शुचिः तास्त्वात्सीत स्वसृष्टा सुसहस्रपरिवत्सरान् तेन नारायणो नाम यदा अपपुरुषोद्भवा द्रव्यं कर्म चकार च स्वभावो जीव एव च यदनुग्रहतः सन्ति न सन्ति यदुपेक्षया एको नानान्विच्छिन् लोकतल्पान् समुत्थितान् वीर्यं हिरण्मयं देवो मायाव्यसृजन्ति आदिदैवम् अथाध्यात्मम् आदिभूतम् इति प्रभु अथेकं पौरुषं वीर्यं त्रिधा या विद्यते शृणु अन्तः शरीर आकाशात् पुरुषस्य विचेष्टतः ओजस्सहो बलज्जग्ने ततः प्राणो महानसु अनुप्राणन्ति यप्राणा प्राणान्तं सर्वजन्तुषु अपानन्ति नरदेवमिवानुगा प्राणेन क्षिपताक्षूत रुडन्ता जायते प्रभो पिपासतो जक्षतश्च प्राङ्मुखं निरभिद्यत मुखतस्तालुनिर्भिन्नं जिह्वा तत्रोपजायते ततो नानारसे जग्ने जिह्वया योऽधिगम्यते विवक्षो मुखतो भूम्नो वह्निवाग्व्यारतं तयो जले वेतस्य सुचीरं निरोधस्तमजाहित नासिके निरभिद्येत दोधूयति तपस्वनि तत्र वायुगन्धवहो घ्राणो नतीचिद्रुक्षत तदात्मनि निरालोक आत्मानं च दिरक्षत निर्भिन्ने यक्षिणी तस्य ज्योतिचक्षुगुणग्रह बोध्यमानस्य ऋषिभिः आत्मनस्त्रजिदृक्षत कर्णो च दिरभिद्येत दिश श्रोत्रगुणग्रह वस्तुनो मृदकाठिन्य लघु गुर्वोष्णशीततां जगृक्षन् तद्निर्भिन्ना तस्यां रोममहीरुहा तच्च तत्र चान्तर्बहिः तत्त्वच्च लब्धगुणो वृत हस्तोरुरुहतुस्तस्य नानाकर्मचिकीर्षया तयोस्तु बलमिन्द्रश्च आदानम् उभयाश्रयं गतिं जिगीषतपादो रुहाते अभिकामिकां तद्भ्यां यज्ञस्वयं हव्यं कर्मभिः क्रियते नृभिः निरभिद्यवशिष्णो वै प्रजानन्दामृतार्थिनः उपस्थ आसीत् कामानां प्रियं तदुभयाश्रयम् उत्सितस्तृक्षो धातुमलं निरभिद्यत वै गुदं ततः पायुस्ततो मित्र उत्सर्गम् उभयाश्रय आसिप्यस्तृप्यो पुरः पूर्यानाभिद्वारमपानतः तत्रापानस्ततो मृत्यु पृथक् उभयमाश्रय आदित्सौरद अन्नपाना आसनं कुक्षतत्र नाडयः नद्यः समुद्राश्च तुष्टि पुष्टि तदाश्रये निदिद्या सौरात्मा माया हृदयं निरभिद्यत ततो मनस्ततश्चन्द्र सङ्कल्पकाममेव च त्वक्चर्ममास रुधिरं मेदो मज्जास्ति धातव भूम्यत्तेजो मया सप्त प्राणो व्यायाम्बुवायुभिः गुणात्मकानीन्द्रियाणि भूतादिप्रभवा गुणा मनस्सर्वविकारात्मा बुद्धिः विज्ञानरूपिणी एतद्भगवतो रूपं स्थूलं ते व्यारतं मया मह्यादिभिश्चावरणे अष्टभिः बहिश्रावृतम् अतः परं सूक्ष्मत अव्यक्तं
निर्विशेषणम् अनादिमध्यनिधनं नित्यं वाग्मनसः परम् अमुनि भगवद्रूपे मया ते अनुवर्णिते उभे अपि न गृह्णन्ति माया सृष्टे विपश्चितः स वाच्यवाचकतया भगवान् ब्रह्मरूपदृग् नामरूपक्रिया धत्ते स कर्मकः प्रजापतिन्मनुन् देवान् ऋषीन् पितृगणान् पृथक् सिद्धचारणगन्धर्वान् विद्याद्रासुरगुह्यकान् किन्नराप्सरसो नागान् सर्पान् किं पुरुषरोगान् मातृरक्षपिशाचाश्च प्रेतभूतविनायकान् कुष्माण्डोन्मादवेतालान् यातुधानान् ग्रहानपि खगान् मृगान् पशून् वृक्षान् गिरीन् नृपसरिसृपान् द्विविधा चतुर्विधा येन्ये जलस्थलनभगौ सह कुशला मिश्रा कर्मणा गतयस्त्विमा सत्वं रजस्तम इति तीस्रसुरनृका नारका तत्रात्येकैकशो राजन् भिद्यन्ते गदयस्त्रिधा यदेकत्तरोतन्भ्यां स्वभाव उपहन्यते स एवेद जगद्धाता भगवान् धर्मरूपदृक् पुष्णाति स्थापयन् विश्वं तीर्यग्नरसुरात्मभिः ततः कालाग्निरुद्रात्मा यत्सृष्टम् इदमात्मनः सन्नियच्छन्ति कालेन घनानीकमिवानलः इत्थं भावेन कथितो भगवान् भगवत्तमः नेत्थं भावेन हि परं द्रष्टुमर्हन्ति सूरयः नास्ति कर्मणि जन्मादौ परस्यानुविधीयते कर्तृत्वं प्रतिषेधार्थं मायारोपितं हि तत् अयं तु ब्रह्मणकल्प सविकल्प उदाहरतः विधि साधारणयो यत्र सर्गा प्राकृतवैकृताः परिमाणं च कालस्य कल्पलक्षणविग्रहं यथा पुरस्ताद्व्याख्यास्मे पाद्मं कल्पमथो शृणु यदाहं नो भवान् सूत क्षत्ता भागवतोत्तम चचारतीर्थानि भूस्त्वा त्यक्त्वा बन्धुं सुदुस्त्यजान् कुत्र कौशारवेस्तस्य संवादोऽध्यात्मसंश्रितः यद्वा स भगवान् तस्मै पुष्टस्तत्त्वमुवाचः ब्रूहि नस्तदिदं सौम्यं विदुरस्य विचेष्टितं बन्धुत्यागनिमित्तं च तथैवागतवान् पुनः राज्ञा परीक्षिता पृष्टो यदावोचन्महामुनिः तद्वोभिराधस्ते शृणुत राज्ञप्रश्नानुसारतः इति श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसाहस्र्यां पारमहंस्यां संहितायां द्वितीयस्कन्धे पुरुषसंस्थानवर्णन नाम दशमोऽध्यायः इति द्वितीयस्कन्धः समाप्तः। हरि ओं तत्सत्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः।